ओम श्री गणेशाय नमः। अथ श्री शिवगौरी स्तोत्रम्। श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुषेदयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पसृणी गुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्या दरुणाभः परमेश्वरी सहायः रक्ताङ्गचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां
तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः। अंचतपञ्चशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महिं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पसृणीगुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्या दरुणाभः परमेश्वरी सहायः रक्तां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धोलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये
उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्च मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पसृणी गुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्या दरुणाभः परमेश्वरी सहायः रक्ताङ्गचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्च मंच निकटे चक्रासनाध्यासिनीं
सौन्दर्यस्य महिं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पसृणीगुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्या दरुणाभः परमेश्वरी सहायः रक्ताङ्गचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महिं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पसृणीगुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं
लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्या दरुणाभः परमेश्वरी सहायः रक्ताङ्गचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः। अञ्चतपञ्चशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं
वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्या दरुणा भः परमेश्वरी सहायः रक्ताङ्गचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता
परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरंगं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्ष्यपक्ष्यकोव्या दरुणा भग परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धोलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरंगं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्ष्यपक्ष्यकोव्या
दरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्ष्यपक्ष्यकोव्या दरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां
नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडामखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धोलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्या दरुणाभः परमेश्वरी सहायः रक्ताङ्गचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्तां
अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्या दरुणाभः परमेश्वरी सहायः रक्तां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः
अनुरक्तकरां नवेन्दुचूडामखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धोलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पसृणीगुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्या दरुणाभः परमेश्वरी सहायः रक्ताङ्गचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडामखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये
कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसंलोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धोलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसेदयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां भोगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्या दरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादां समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसंलोचने जपासहृदयं रुचौ जपवटाभिरामं करे
जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भसमोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्।